ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हर्तिगं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्तस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य द्वितीयः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तत्र सर्वादौ तावत् तत्र न निपातेर्यद्यदिहन्तकुविन्येच्येच्चणकच्चद्यत्र कृतं न इति नास्ति, निपातेर्यद्यदिहन्त इत्यादि सूत्रे निपातैः किम् इति दलकृत्यविचारः व्याख्यायां यः कृतः, अपि च अन्येपि विचाराः प्रकृतिः, नाम सूत्रस्य अपेक्षा का अस्ति इति तत्र उद्ग्रन्थस्थान् विचारानादाय व्याख्यात्रा ये विचाराः कृताः ते पठिताः। तदनन्तरं नः प्रत्यारम्भे इति सूत्रं पठितं। न हेत्यनेन युक्तं तिङन्तं नानुदात्तम् इति सूत्रस्य अर्थः दृष्टः। तत्र प्रतिषेधयुक्तः आरम्भः प्रत्यारम्भः, प्रत्यारम्भशब्दस्य अर्थः उक्तः। नः भोक्ष्यसे प्रत्यारम्भे किं नः वै तस्मिन् लोके दक्षिणमिच्छन्ति इति प्रत्युदाहरणमपि दृष्टं। ततः सत्यं प्रश्ने इति सूत्रं पठितं। सत्ययुक्तं तिङन्तं नानुदात्तं प्रश्ने इति सूत्रस्य अर्थः दृष्टः। सत्यं भोक्ष्यसे प्रश्ने किं सत्यमिद्वा उतं वयमिन्द्रं स्तवाम इति प्रत्युदाहरणं च दृष्टं। ततः सूत्रं पठितम् अङ्गाप्रातिलोम्ये इति। तत्र अङ्ग इत्यनेन युक्तं तिङन्तं नानुदात्तम् इति सूत्रस्य अर्थः दृष्टः। अङ्गकुरु अप्रातिलोम्ये किम् अङ्गकूजसि वृषला इदानीं ज्ञास्यसि जाल्मा अनभिप्रेतमसौ कुर्वन् प्रतिलोमो भवति इति दलकृत्यविचारः कृतः। ततः सूत्रं पठितं हि च हि युक्तं तिङन्तं नानुदात्तम् इति अर्थः पठितः। आहिष्मा याति आहिरुहन्तम् इति उदाहरणद्वयं तत्र दृष्टं। ततः छन्दस्यनेकमपि साकाङ्क्षम् इति अग्रिमं सूत्रं पठितम्। अस्य अर्थः दृष्टः। हि इत्यनेन युक्तं साकाङ्क्षम् अनेकमपि नानुदात्तम् इति पठितम्। अनृतं हि मत्तो वदति पाप्मान् चैनं युनाति तिङन्तद्वयमपि निहन्यते इति तिङन्तद्वयस्यापि निघातो भवति इति पठितम्। ततः सूत्रं पठितं यावद्यथाभ्याम् आभ्यां युक्तं तिङन्तं नानुदात्तम् इति अर्थः दृष्टः। यथा चित्कण्वमावतम् इति यावद्योगे उदाहरणं व्याख्यायां दृष्टं। तदनन्तरं सूत्रं पठितं पूजायान्नन्तरम् अस्य अर्थः दृष्टः। यावद्यथाभ्यां युक्तम् अनन्तरं तिङन्तं पूजायां नाननुदात्तम् इति। यावत् पचति शोभनं यथा पचति शोभनं पूजायां किं यावन् भुङ्क्ते अनन्तरं किं यावद्देवदत्तः पचति शोभनं पूर्वेणात्र निघातः प्रतिषिध्यते इत्युक्तम्। ततः सूत्रं पठितम् उपसर्गव्यपेतञ्च। तत्र सूत्रस्य अर्थः दृष्टः। यावद्यथाभ्यां युक्तम् अनन्तरम् उपसर्गेण व्यवहितं तिङन्तं पूजायां विषये नाननुदात्तं स्यात् इति।
तत्र पूर्वेण अनन्तरम् इत्युक्तम् उपसर्गव्यवधानार्थं वचनं यावत् प्रपचति शोभनम् अनन्तरमित्येव यावद्देवदत्तः प्रपचति शोभनम् इति एतत् सूत्रगतानि उदाहरणानि च पठितानि। एतावन्ति सूत्राणि पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। पूजायां नानुदात्तमिति अनुदात्त एव भवतीत्यर्थः यावद्देवदत्त इति पूर्वेणात्र निघातप्रतिषेधः व्यवाये यदि भवति तर्हि उपसर्गेणैवेति नियमात् अत्रादिप्रसङ्गाभावे अनन्तरग्रहणं शक्यम् अकर्तुम्। उपसर्ग यावद्यथाभ्यां युक्तम् अनन्तरम् उपसर्गेण व्यवहितं तिङन्तं पूजायां विषये नाननुदात्तं स्यात् अनन्तरमित्येवेति तच्चानन्तर्यं सोपसर्गस्य न तिङन्तमात्रस्य प्रपचतीति प्रशब्दः आद्युदात्तः इति एतावत्पर्यन्तः च व्याख्याभागः गते पाठे अस्माभिः पठितः इति एतावान् विशेषः गते पाठे प्रवृत्तः। अयं तिङन्तस्वरप्रकरणस्य अस्माकं क्रमे द्वितीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् तिङन्तस्वरप्रकरणस्य अस्माकं क्रमे तृतीय एष पाठः आरब्धः भवति। तत्र अग्रिमं सूत्रम् इदानीं पठ्यते। तत्र व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति तुपश्य। मूले यदि सूत्रं पश्यामः तर्हि तद् भवति एवं तुपश्य पश्यता हैः पूजायाम् इत्यस्ति। अस्य सूत्रस्य पदपरिचयः प्राप्तव्यः। तत्र तुपश्य पश्यता हैः इति तृतीया विभक्तेः बहुवचनान्तं पदं भवति। पूजायाम् इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। प्रकृते तिङः आदौ विग्रहमपि पश्यामः। तत्र तुश्च पश्यश्च पश्यतश्च अहश्च एतेषाम् इतरेतरयोगद्वन्द्वः भवति। ततः तृतीयान्तमिदं पदम् अस्माभिः ज्ञातव्यं भवति। पूजायाम् इति तु उक्तमेव, सप्तम्यन्तम् असमस्तपदं। तिङः इत्यतः तिङ् इत्यनुवर्तते, न लुट् इत्यतः न इत्यनुवर्तते, अनुदात्तं सर्वमपादादौ इति सूत्रमत्र अनुवर्तते, पदात् पदस्य इति एतद् अधिकारद्वयं च अत्र सम्पद्यते। तर्हि सूत्रार्थः अत्र द्रष्टव्यः। व्याख्याता कथयति तु प्रभृतीनि पूजाविषयाणि इति। पूजा इति विषयः अस्ति येषां तादृशानि इमानि पूजाविषयाणि वर्तन्ते। मूले सूत्रार्थं पश्यामः। एभिः युक्तं तिङन्तं न निहन्यते पूजायां गम्यमानायाम् एभिः पदैः यानि पदानि अत्र पठितानि सन्ति, तिङन्तं यद् वर्तते तस्य निघातः न भवति। तिङः इत्यनेन अथवा प्रकारान्तरेण वा प्राप्तः निघातः प्रकृते न भवति इति उच्यते। इति तत्र सूत्रस्य अर्थो भवति। इदानीम् उदाहरणं पश्यामः। तत्र आदः स्वधामनु पुनर्गर्भत्वमेरिरे इति प्रकृत उदाहरणे तत्र सूत्रे यः पठितः अह इति शब्दः अनेकस्मिन् शब्दे अह इति यः पठितः तस्य योगः अस्ति। आदः अह इति स्वधाम् अनु पुनर्गर्भत्वम् एरिरे इति अत्र लिटः प्रयोगः वर्तते। लिटस्तझयोरेशिरे च इरे च इति भवति। अतः प्रकृते अह इति योगे सति अह इत्यनेन योगे सति
तत्र अतिङन्तात् परतः एरिरे इति यत् क्रियापदं वर्तते, तिङन्तं वर्तते, तस्य सर्वानुदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण तु पश्यताहैः पूजायाम् इत्यनेन तत्र निषेधः क्रियते। अतः इरेच् इति चिदन्तता वर्तते अस्य क्रियापदस्य, चितः इत्यनेन अन्तोदात्तता भवति, ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च तत्र भवति। एवं खलु। अत्र मूले अह इति एतदेकमादाय एव उदाहरणं दृश्यमानं वर्तते। अन्यानि अपि अत्र उदाहरणानि भवन्ति। व्याख्याता कथयति पश्यन्तु। उदाहरणानि तु माणवो भुङ्क्ते, माणवको भुङ्क्ते, न कश्चन माणवकः अस्ति, सः भुङ्क्ते। पश्य माणवको भुङ्क्ते, पश्य इत्येतस्य योगे तत्र पश्य माणवको भुङ्क्ते इति उदाहरणं भवति। तत्रापि नाम माणवकः इति अतिङन्तात् परतः तिङन्तं यद् वर्तते भुङ्क्ते, तस्य तिङतिङः इत्यनेन सर्वानुदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण निषेधः क्रियते। अग्रे कथयति माणवकस्तु भुङ्क्ते इति तु शब्दयोगे इदम् उदाहरणं वर्तते। वस्तुतः तु इति आदौ वर्तते सूत्रे, अतः तस्य उदाहरणविचारः आदौ कर्तव्यः, परन्तु अस्तु कथञ्चिदपि कर्तुं शक्यते। आम्, माणवकस्तु भुङ्क्ते इति आश्चर्ये तु शब्दः इति भोजनस्य पूजा गम्यते। पूजापि विचारणीया खलु, सर्वत्र पूजार्थोऽपि गम्यमानः स्यात्। एवमन्यत्रापि नाम अन्येषु उदाहरणेषु अपि एवमेव अवगन्तव्यम्। अतः माणवकस्तु भुङ्क्ते इति, अपि च पश्य माणवको भुङ्क्ते इति पश्ययोगे उदाहरणं, पश्य इत्यपि तत्र क्रियापदमेव। पश्यत माणवको भुङ्क्ते, पश्यत इत्यपि क्रियापदमेव अस्ति, तद्योगे अपि प्रकृते सर्वानुदात्तता या भवति तस्याः निषेधः उच्यते। सम्यक्। अतः अन्यानि अपि उदाहरणानि यानि तत्र मूले नोक्तानि दृश्यन्ते, तानि अपि अत्र उह्यानि, तानि अपि अत्र द्रष्टव्यानि। समीचीनम्। अग्रे कथयति व्याख्यातारं पश्यामः। पूजायां किं पश्य मृगो धावति। अत्र पूजार्थः नास्ति, तत्त्वकथनमेतत्। मृगः धावनं कुर्वन् अस्ति, तत् पश्य इति। अतः अत्र सम्माननार्थः पूजार्थो वा तथा किमपि नास्ति, धावन्नस्ति तं पश्य इति तावदेव। यानि तु उक्तानि उदाहरणानि तत्र पूजार्थः अपि अपेक्षितः, तदा एव निषेधः। सम्यक्। इदानीम् अग्रे केचन विचाराः अत्र उच्यन्ते व्याख्यात्रा। ननु पूजायां नानन्तरम् इत्यतः पूजायाम् इति वर्तमाने, नाम तस्य अनुवृत्तिः अत्र भवत्येव खलु। पूजाग्रहणं व्यर्थम् इति चेत् नैवं, नाम तर्हि प्रकृतसूत्रे पूजाग्रहणं न कर्तव्यं, तद् व्यर्थम् इति चेत् तथा न भवति। पूजाग्रहणं निघातप्रतिषेधार्थं, सर्वानुदात्ततायाः प्रतिषेधार्थं प्रकृते पूजाग्रहणं वर्तते। तद्धि पूजाग्रहणं प्रतिषेधेन सम्बद्धं। सम्यक्। ततश्च तदनुवृत्ता विहापि, एवं खलु। न लुट् इत्यादिके विषये प्रतिषेधस्य प्रतिषेधः स्यात्। न लुट् इति निषेधः यः आरब्धः वर्तते, तस्य प्रतिषेधस्य प्रतिषेधः स्यात्। मा भूदेवं, नाम तथा न भवेत्, निघातस्यैव यथा स्यात् इत्येतदर्थं पूजाग्रहणं वर्तते। किञ्च अनन्तरम् इत्येवं तदभूत् इह अविशेषेण इष्यते। तत्र आनन्तर्यमपि अपेक्षितम्, अव्यवहितत्वमपि अपेक्षितं, तस्यापि अत्र सम्बन्धः यथा न स्यात्। अत्र तु मध्ये अन्येषां व्यवधानमपि उदाहरणेषु अस्माभिः दृष्टमेव, अपि च सः तद्व्यवधानं प्रकृते सह्यं वर्तते, प्रचलति। अतः अविशेषेण व्यवधानमस्ति, मानवः अस्ति इति अविशेषेण प्रकृते इष्यते इति एतदर्थं प्रकृते पूजाग्रहणं
अपेक्षितं वर्तते इति विचारः अत्र ग्रन्थकारेण कृतः। अयं विचारः सर्वोपि शेखरग्रन्थे अपि अस्ति। अतः कदाचित् भाष्यादिषु अपि स्यात् द्रष्टव्यः, किन्तु सद्यः अत्र शेखरं पश्यामश्चेत् तत्रापि एते विचाराः दृश्यमानाः सन्ति इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते अहो च इति। तत्र अहो इति यत् पदं वर्तते तद् अव्ययभूतं वर्तते। च इति अपि अव्ययभूतमेव अस्ति। प्रकृते तदेव गतसूत्रात् तु पश्यताः इह पूजायाम् इत्यतः पूजायाम् इत्यनुवर्तते। किञ्च तिङः इत्यतः तिङ् इत्यनुवर्तते। अपि च नलुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ इति पदात् इति पदस्य इति एते च अधिकाराः अत्र सम्बध्यन्ते। ततः सूत्रार्थः द्रष्टव्यः। मूले उक्तम् एतद्योगे नानुदात्तं पूजायाम् इति। नाम एतद्योगे किं नानुदात्तम् इति चेत् तिङन्तम्। एवं खलु, तद् सर्वानुदात्ततां न प्राप्नोति, पूजा गम्यमाना भवेत्। व्याख्याता कथयति अहो देवदत्तः पचति शोभनमित्युदाहरणं मूले। अहो देवदत्तः पचति शोभनं नाम अत्र अहो इति आश्चर्यादिषु तु भवत्येव, परन्तु प्रकृते एतादृशवाक्येन पूजा तस्य सम्माननमपि गम्यमानं वर्तते। सम्यक् पचति इति। अतः प्रकृते तिङः इत्यनेन पचति इत्यस्य सर्वानुदात्तता या प्राप्ता नाम निघातः यः प्राप्तः सः अहो च इत्यनेन निषिध्यते इति भावः। अतः तत्र पचति इत्यत्र यथायथं स्वरान्तरव्यवस्था भवति। पचति धातोः इति स्वरः भवति, उदात्तस्वरः भवति, शप् विकरणप्रत्ययः अनुदात्तौ सुप्पितौ इत्यनेन अनुदात्तः भवति। तिप् इत्यत्रापि अनुदात्तः स्वरः भवति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं तत्र भवति। नाम चकारात् परतः अकारः स्वरितः सम्पद्यते। व्याख्याता कथयति पृथग्योगकरणम् उत्तरार्थं। नाम पृथक्तया अत्र सूत्रं यत् कृतं वर्तते तदुत्तरार्थं वर्तते। नाम अग्रे तस्य अपेक्षा अस्ति। अन्यथा गतसूत्रेव अहो इत्येतस्यापि निवेशः कर्तुं शक्यते स्म खलु। कथयति उत्तरः अहो योगः एव यथा स्यात्। नाम इतः अग्रिमसूत्रे अहो इत्यस्य एव सम्बन्धः यथा स्यात् तत् अस्य एव अनुवर्तनं यथा स्यात्। कथयति अग्रे तु प्रभृतिभिर्योगो मा भूत्। तु प्रभृतयः तत्र यथा न सम्बध्येरन्, यथा सम्बन्धं न स्थापयेयुः, अथवा तेषाम् अनुवर्तनं तत्र यथा न स्यात् तदर्थम् अत्र पृथक्तया सूत्रं कृतं वर्तते इति भावः। इति एतावान् विशेषः अहो च इति सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। कथयति शेषे, मूलं पश्यामश्चेत् सूत्रं भवति शेषे विभाषा इति। तत्र शेषे इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। विभाषा इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं पदं भवति। प्रकृते अहो च इत्यतः अहो इत्यनुवर्तते, तिङः इत्यतः तिङ् इत्यनुवर्तते, नलुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ पदात् पदस्य एते अधिकाराः अत्र सम्बध्यन्ते। सम्यक्। व्याख्याता कथयति पूर्वं पूजायाम् इत्युक्तत्वात्
ततोऽन्यः शेषः इत्याह पूजायाम् इति मूले सूत्रार्थः द्रष्टव्यः। अहो इत्यनेन युक्तं तिङन्तं वा अनुदात्तं पूजायाम्। अत्र ईषत् पाठः परिष्करणीयः। वानुदात्तं पूजायाम् इति नास्ति, वानुदात्तमपूजायाम् इति वक्तव्यम्। अर्थात् वानुदात्तम् अपूजायाम् इत्यस्ति। पुस्तकान्तरेषु पाठः अत्र सम्यक् दृश्यमानः अपि अस्ति। मम पुस्तके कश्चन दोषः मया लक्षितः, नाम मोतिलाल् बनारसिदासतः यत् प्रकाशितम् अस्ति पुस्तकं, तत्र दोषः लक्षितः। यदि भवतां सविधे अपि तत् पुस्तकम् अस्ति तर्हि कृपया परिष्कुर्वन्तु। अतः अपूजार्थे अत्र अपूजार्थः अत्र शेषः वक्तव्यः। यथा उक्तादन्यः शेषः खलु, अतः सम्यक् अत्र उदाह्रियते। अहो कटं करिष्यति इति अस्ति, विकल्पेन भवति इत्युक्तं खलु। अतः व्याख्याता कथयति पक्षे अस्य प्रत्ययस्वरः कस्य करिष्यति इत्येतस्य, नाम प्रत्ययस्वरमादाय ततः शेषनिघातः भवति इति भावः। एवं खलु। नाम तत्र विकल्पेन निषेधः भवति। एकस्मिन् पक्षे निघातस्य निषेधो भवति, अपरस्मिन् पक्षे यथा यथं स्वरः तत्र प्रवर्तते इति भावः। अग्रे व्याख्या किं कथयति, अनाश्चर्यभूतमेव वस्तु असूयया आश्चर्यवत् प्रतिपाद्यते न पूजा इति। अहो कटं करिष्यति इति खलु उच्यमानं वर्तते उदाहरणे, तत्र पूजा नास्ति इति विवृणोति व्याख्याता। अनाश्चर्यभूतं वस्तु असूयया आश्चर्यवत् प्रतिपाद्यते, पूजा तथा न प्रतिपाद्यते इति भावः। ओ देवदत्तः कटं करोषि, तत्र देवदत्तः कटं करिष्यति इति तत्र असूयादिभावः भावद्वारा तत्र यद्यत्र नाम अनाश्चर्यभूतं वस्तु भवति तद्, परन्तु आश्चर्यवत् कृत्वा प्रतिपाद्यते, तत्र असूयाकारणं भवति, छद्मव्यवहारः इव। अतः पूजा अत्र न गम्यमाना अस्ति, एवं खलु। अत एव सूत्रार्थे उक्तं खलु वानुदात्तम् अपूजायाम् इति। अग्रे कथयति शेषग्रहणं स्पष्टार्थं योगविभागसामर्थ्यात् इति। शेषग्रहणमत्र यद् वर्तते तत् स्पष्टार्थं वर्तते। अन्यथा योगविभागसामर्थ्यादेव शेषार्थः अत्र लभ्यते खलु। अतः स्पष्टप्रतिपत्त्यर्थमेव अस्ति, शेषग्रहणं न क्रियते चेदपि चिन्ता नास्ति। अत्र ईषत् पाठः लुप्तः अस्ति, अतः अहं पुस्तकान्तरे अत्र पाठं पश्यामि। नाम योगविभागसामर्थ्यात् इति पदोत्तरं पाठः एवम् अस्ति। योगविभागसामर्थ्यादेव पूर्वप्रकृतेषु किञ्चिन्नानुवर्तते इति संज्ञायां तत्र तृतीय एवं संज्ञायां तत्र च अनुकृष्टत्वात् पूजायाम् इत्येतन्निवर्तिष्यते इति भावः इति क्वचित् अन्यत्र मया पाठः दृश्यमानः वर्तते। मोतिलाल् बनारसिदास् पुस्तकप्रकाशने अयं पाठः न दृश्यमानः अस्ति, यत्र सुबोधिनीशेखरव्याख्ये वर्तेते। अतः एवमपि पङ्क्त्यन्तरं दृश्यते, तद्दृष्ट्वापि तत्र समन्वयनाय यत्नः कर्तुं शक्यते, परन्तु प्रकृते तु एतावतापि समन्वयनं भवति। नाम शेषग्रहणं स्पष्टार्थं योगविभागसामर्थ्यात् तावत्। एवं खलु। प्रकारान्तरेण या पङ्क्तिः उक्ता तत्र पुनः तां पङ्क्तिं पठन् अस्मि। योगविभागसामर्थ्यादेव पूर्वप्रकृतेषु किञ्चित् नानुवर्तते, नाम पूर्वप्रकृतेषु सूत्रेषु अत्र किञ्चन नानुवर्तते, नाम अनुवृत्तिः न भवति इति संज्ञायां तत्रापि पाठान्तरं यद् मया दृश्यमानं वर्तते तत्रापि सम्पादकः लिखति तत्र क्वचिन्न
इति संज्ञायां तत्र क्वचिन्न इति अथवा संज्ञायां क्वचिन्न इत्यपि पाठः दृश्यते। क्वचिन्न च अनुकृष्टत्वात् पूजायाम् इत्येतन् निवर्तिष्यते इति भावः। नाम योगविभागसामर्थ्यादेव पूजायाम् इत्येतस्य निवृत्तिः भवति। तदेव तत्रापि अभिप्रायः अयमेव वर्तते। योगविभागसामर्थ्यादेव तत्र पूजार्थनिवृत्तिः भविष्यति। अतः शेषग्रहणं प्रकृतिस्पष्टार्थम् इत्येव वक्तव्यं, तस्य विशेषेण प्रयोजनं नास्ति इति भावः। सम्यक्। एतदनन्तरं यावत् पुरा इति आरब्धवान् खलु, ततः पूर्वमपि ईषत् पाठः अत्र लुप्तः वर्तते। नाम अग्रिमसूत्रस्य आरम्भः अस्ति अत्र। तत्र एवमस्ति, पुरा पुरा विद्युते पुरा विद्योतते विद्युतिति, एवं पाठः अत्र वर्तते। सूत्रारम्भः क्वचित् स्थूलाक्षरैः पाठान्तरे कृतः दृश्यते। अतः तत्रापि वयम् अवधानं कुर्मः। नाम यावत् पुरा इति गतसूत्रसम्बद्धः विचारः नास्ति, नाम शेषविभाषा इति सूत्रसम्बद्धः विचारः नास्ति, शेषविभाषा इति सूत्रस्थः विचारः तु सम्पन्नः अस्ति इति भावः। समीचीनम्। अस्तु, तर्हि शेषविभाषा इति सूत्रगतः एतावान् विशेषः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। तत्र सूत्रं भवति पुरा च परीप्सायाम् इति भवति सूत्रं। तत्र सूत्रस्य पदपरिचयं प्राप्नुमः। पुरा इति अव्ययं वर्तते, च इत्यपि अव्ययं वर्तते, परीप्सायाम् इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। समीचीनम्। आम्, प्रकृते किं किम् अनुवर्तते इत्यपि विवेकः कर्तव्यः। तत्र शेषे विभाषा इत्यतः विभाषा इत्यनुवर्तते। अहो च इत्यतः अहो इत्यनुवर्तते। ततः तिङतिङः इत्यतः तिङ् इत्यनुवर्तते। नलुट् इत्यतः न, अनुदात्तं सर्वमपादादौ इति पदात् इति पदस्य इति एते च अधिकाराः अत्र सम्पद्यन्ते। सम्यक्। ततः सूत्रस्य अर्थः द्रष्टव्यः। तत्र मूले कथयति, पुरा इत्यनेन युक्तं वानुदात्तं त्वरायाम् इति। परीप्सा अर्थात् त्वरा, शीघ्रता, शैघ्र्यं वा, तादृशे अर्थे गम्यमाने पुरा इति यः शब्दः अथवा अव्ययं, तेन युक्तं यत् तिङन्तं वर्तते तस्य विकल्पेन सर्वानुदात्तता भवति। विकल्पेन सर्वानुदात्तता न भवति। नाम निषेधप्रसङ्गे स्मः खलु वयम्, अतः एकस्मिन्नेव पक्षे निषेधः, अपरस्मिन् पक्षे तु निषेधो न भवति इति भावः। समीचीनम्। इदानीं पश्यन्तु, व्याख्याता किं कथयति। यावत् पुरा इति भविष्यति लट्, नाम उदाहरणचर्चाम् आरब्धवान् अस्ति एषः। पाठभेदः अस्ति इति उक्तं खलु, स्थूलाक्षरैः अन्यत्र इङ्गितं कृतं दृश्यते मूले उदाहरणे अपि। पुरा विद्योतते विद्युत् इत्यस्ति। कथयति व्याख्याता, यावत् पुरा निपातयोर्लट् इति लकारार्थप्रकरणे सूत्रं पठितं खलु, तद्गते इति भविष्यति लट्, भविष्यदर्थे अयं लट् लकारः वर्तते। क्व अधीष्वमाणवक पुरा विद्योतते विद्युत् इति, विद्योतते इति यः लट् प्रयुक्तः वर्तते। कथयति, विद्योतनादौ अवध्ययनं धर्मप्रतिषिद्धं, क्षन्तव्यम्, अवध्ययनम् इति न, तत्र विद्योतनादौ अध्ययनं, विद्योतनादावध्ययनं, विद्योतनादौ अध्ययनं न कर्तव्यं, धर्मशास्त्रप्रतिषिद्धं, नाम धर्मशास्त्रे तस्य निषेधः कृतः वर्तते। नाम भोः माणवक, झटिति पठ, झटिति अद्यतनपाठं समापय,
मेघाः दृश्यन्ते आकाशे अचिरेण तत्र कदाचित् तडित् पतेत् नाम विद्युत् अत्र पतेत्, विद्युतः दर्शनं स्यात्, तत्र अध्ययनं न कर्तव्यम् इति धर्मशास्त्रे उक्तं वर्तते। अतः तदुपन्यासेन त्वरितम् अधीष्व इति गम्यते। झटिति झटिति तत्र पठतं, झटिति झटिति अध्ययनं कुरु इति। सम्यक्। अतः एतादृशे अर्थे गम्यमाने प्रकृते विद्योतते इति यत् तिङन्तं पुरा इति अतिङन्तात् परतः वर्तते, तत् तिङतिङः इत्यनेन सर्वनिघातः नित्यं प्राप्तः, परन्तु प्रकृते एतेन विकल्पः क्रियते। अतः कथयति पक्षे द्योतते इति धातुस्वरेण आद्युदात्तता भवति, ततः शेषनिघातादिकं भवति। अतः पक्षे सा स्वरव्यवस्था भवत्येव, परन्तु एतेन सूत्रेण तु प्रकृते विकल्पेन तत्र त्वरायां गम्यमानायां विकल्पेन अनुदात्तविधानम् अत्र क्रियते, अथवा निघातस्य निषेधः विकल्पेन क्रियते इति भावः। कथयति तास्यनुदात्त इति लसार्वधातुकनिघातः इति, न लसार्वधातुकनिघातः प्रकृते भवति। ततः यथा यथमत्र उदात्तादनुदात्तस्य स्वरितः अपि च स्वरितात् संहितायाम् अनुदात्तानाम् इति प्रचयादिकम् अपि अवगन्तव्यम्। सम्यक्। अग्रे किं कथयति न तेन स्म पुराधीयत इति मूले कथयति खलु निकटगामिन्यत्र पुराशब्दः, निकटगामिनि अत्र पुराशब्दः वर्तते, निकटगामिनि कालार्थे अत्र पुराशब्दः प्रयुक्तः वर्तते। परीप्सायां किं नाम अत्र नाम उदाहरणे क्व पुरा विद्योतते विद्युत् इत्यत्र अग्रे प्रत्युदाहरणं क्रियते। प्रत्युदाहरणं दलकृत्यं पृच्छति किं परीप्सायां किं न तेन पुरा स्म धीयते, तत्रैव व्याख्याता अपि विचारयन् अस्ति। न तेन स्म पुरा धीयते कथयति लट् स्मे इति भूते लट्, अत्र भूते लट् वर्तते। अत्र भूतस्य अध्ययनस्य चिरकालप्रवृत्तित्वं गम्यते, न त्वरा, चिरकालप्रवृत्तित्वं तत्र वर्तते अस्ति इति कृत्वा तत्र त्वरा प्रसङ्गः नास्ति, त्वरा तत्र गम्यमाना नास्ति इति। त्वराप्रसङ्गः नाम शैघ्र्यप्रसङ्गः नास्ति इति कृत्वा तत्र उक्तः विकल्पः अपि न भवति, अपि तु तिङतिङः इति निषेधः एव प्रवर्तते इति। तत्र कथयति चिरातीते अत्र पुरा इति, चिरेण अतीते अर्थे प्रकृते पुरा इति शब्दः प्रयुक्तः वर्तते। तर्हि पुरा इत्येतस्य पश्यन्तु अर्थभेदाः भवन्ति इत्यपि अस्माभिः अत्र दृष्टं ज्ञातम् इति। एतावान् विषयः एतत् सूत्रगतः भवति पुरा च परीप्सायाम् इत्यत्र। अग्रिमं सूत्रमधुना पठनीयं वर्तते। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति नन्वि। मूलं पश्यामश्चेत् तत्र सूत्रं दृश्यते नन्वित्यनुज्ञैषणायाम् इति। अस्य सूत्रस्य पदच्छेदः प्राप्तव्यः, पदच्छेदः द्रष्टव्यः। प्रथमं पदं भवति ननु, तद् अव्ययभूतं। सम्यक्। अनुज्ञैषणायाम् इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। तत्र अनुज्ञायाः एषण अनुज्ञैषण इत्येवं षष्ठीसमासः भवति। तस्याम् अनुज्ञैषणायाम् इति समीचीनं। तिङतिङः इत्यतः तिङ् इत्यनुवर्तते, नलुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ पदात् पदस्य इमे अधिकाराः च अत्र सम्पद्यन्ते। सूत्रार्थः द्रष्टव्यः। ततः पूर्वं का नाम अनुज्ञा
इति यद्व्याख्यात्रा अत्र विचार्यमाणमस्ति तत् पश्यामः। व्याख्याता कथयति, किञ्चित् कर्तुं स्वयमेव उद्यतस्य एवं क्रियताम् इति अभ्युपगमः अनुज्ञः। नाम कश्चन वर्तते, सः किञ्चित् कार्यं कर्तुं स्वयमेव उद्यतः वर्तते, उद्युक्तः वर्तते। तस्य एवं क्रियतां, नाम एतत् कार्यमस्ति तद् एवं कर्तव्यम्, एवं कुरु अथवा एवं करोतु इति अभ्युपगमः, एतादृशः यः अभ्युपगमः भवति सः अभ्युपगमः अनुज्ञा इत्युच्यते। तस्याः एषणा प्रार्थना अनुज्ञैषणा, अनुज्ञा प्रार्थना इत्यर्थः। एवं खलु इति अस्ति। तदाह अनुज्ञा प्रार्थनायां मूले सूत्रार्थः द्रष्टव्यः। नन्वित्यनेन युक्तं तिङन्तं नानुदात्तम् अनुज्ञा प्रार्थनायां, नाम अनुज्ञायाः प्रार्थनायां गम्यमानायाम् अस्य ननु इत्यनेन युक्तं यत् तिङन्तं वर्तते तत् अनुदात्ततां न भजते तिङतिङः इत्यनेन। सम्यक्। तत्र उदाहरणं पश्यामः। ननु गच्छामि भोः, अनुजानीहि मां गच्छन्तम् इत्यर्थः। नाम अहं गच्छामि, अनुजानीहि मां गच्छन्तम् इत्यर्थः। नाम मां गच्छन्तम् अथवा मां गन्तुं तत्र अनुज्ञां देहि इति भावः। उदाहरणे वर्तमानसामीप्ये लटु। ननु गच्छामि भोः, वर्तमानसामीप्ये वर्तमानवद्वा इति खलु पठितम् इत्यस्ति। प्रत्युदाहरणे ननु पृष्ठप्रतिवचने इति भूते लट्। एवं खलु तत्र प्रत्युदाहरणविचारः तु पश्चात् अस्माभिः करिष्यते। आदौ उदाहरणम् अवगतं खलु। ननु गच्छामि भोः, तर्हि अत्र गच्छामि इत्येतस्य सर्वनिघातः प्राप्तः, परन्तु प्रकृतसूत्रेण नन्वित्यनुज्ञैषणायाम् इत्यनेन तस्य सर्वानुदात्तस्य निषेधः क्रियते इति अर्थः। सम्यक्। ततः अर्थः उक्तः, अनुजानीहि मां गच्छन्तम् इति अर्थः उक्तः। प्रत्युदाहरणं पश्यन्तु किम् तत्र आदौ उक्तवान् व्याख्याता। प्रत्युदाहरणे ननु पृष्ठप्रतिवचने इति भूते लट्। ततः कथयति अन्विति किमिति। मूले उक्तं खलु अन्विति किं, नाम अनुज्ञैषणायाम् इति किमित्यर्थः इति भावः। ननु इति नन्वित्यनुज्ञैषणायाम्, अपि च पदच्छेदकरणवेलायाम् अत्र त्रीणि पदानि भवन्ति खलु। मया पदद्वयमेव उक्तं यदि, तर्हि तत् परिष्करणीयं। ननु इति एकं पदम्, इति इति अपरं पदम्, एषणायाम् इति च पदान्तरं भवति। अस्तु। अनुज्ञैषणायाम् इति किमित्यर्थः, अङ्गाप्रादिलोम्ये इत्यादिवत् इति करणं विनापि सिद्धे एकनिपातोऽयं प्रदर्शनार्थम् इति शब्दः। अन्यथा द्वयोर्निपातयोः ग्रहणं सम्भाव्येत इति। यतः न इति पृथक् निपातः, पुनः नु इत्यपि पृथक् निपातः वर्तते। अतः तथा न, ननु इति एव निपातः अत्र अस्ति इति प्रदर्शनाय प्रकृते इति ग्रहणं कृतं वर्तते इति भावः। सम्यक्। अस्तु। तर्हि प्रत्युदाहरणमितोपि अस्माभिः न दृष्टं खलु। अन्विति किम्, अकार्षीः कटं त्वं ननु करोमि, पृष्ठप्रतिवचनम् एतत्। नाम अकार्षीः कटं त्वम् इति पृष्टं, ननु करोमि, अधुना करोमि, क्रियते इति। अतः अत्र काचित् नाम अनुज्ञा वा अथवा अनुज्ञायाः एषणा वा इति एतादृशः प्रसङ्गः नास्ति इति कृत्वा प्रकृते तिङतिङः इत्यनेन निघातः तत्र भवति। नाम ननु करोमि इत्यत्र करोमि इत्येतस्य तिङन्तस्य पदस्य इति भावः। सम्यक्।
तदेव उक्तं पृष्ठप्रतिवचनम् एतत् अत एव उक्तवान् खलु ननु पृष्ठप्रतिवचने इति भूते लट् इति च तत्र भूते लट् लकार नाम ननु करोमि नाम कृतवान् इति भूते लट् अस्ति तत्र अतः अधुना करोमि इति वर्तमानार्थः नास्ति तत्र इत्यपि अवधानं कर्तव्यं सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। किं क्रिया मूले पश्यामश्चेत् सूत्रं भवत्येवं किं क्रिया प्रश्नेऽनुपसर्गमप्रतिषिद्धम् इत्यस्ति। तत्र सूत्रस्य पदपरिचयः प्राप्तव्यः। किम् इति प्रथमं पदं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। क्रियाप्रश्ने इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। अनुपसर्गम् इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। अप्रतिषिद्धम् इत्यपि प्रथमाविभक्तेः एकवचनान्तं पदं भवति। क्रियायाः प्रश्नः क्रियाप्रश्नः तस्मिन् क्रियाप्रश्ने न विद्यते उपसर्गः अस्य इति अनुपसर्गं सम्यक् अथवा अविद्यमानः उपसर्गः अस्य इति अनुपसर्गम् इति बहुव्रीहिः भवति। न प्रतिषिद्धम् अस्य इति अप्रतिषिद्धम् अथवा अविद्यमानं प्रतिषिद्धम् अविद्यमानं प्रतिषिद्धं यस्य तत् अप्रतिषिद्धम् इति इत्यस्ति। नाम किं क्रियाप्रश्ने अनुपसर्गम् अप्रतिषिद्धं नाम अनुपसर्गम् इति अप्रतिषिद्धम् इति च तत्र तिङन्तस्य विशेषणभूतं भवति। तदग्रे ज्ञास्यते। यदा सूत्रार्थं वयं पठिष्यामः। तिङतिङः इत्यतः तिङ् इत्यनुवर्तते। नलुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ पदात् पदस्य एते च अधिकाराः अत्र सम्बध्यन्ते। सूत्रार्थः द्रष्टव्यः। तत्र व्याख्यातादौ किं कथयन्नस्ति अप्रतिषिद्धमिति अप्रतिषिद्धार्थमित्यर्थः। अस्तु सूत्रार्थमादौ पश्यामः। क्रियाप्रश्ने वर्तमानेन किं शब्देन युक्तं तिङन्तं नानुदात्तं। क्रियाप्रश्नार्थे अपि किम् इति शब्दः प्रयुज्यते। तेन युक्तं यत् तिङन्तं वर्तते तद् नानुदात्तम् अनुदात्तं न भवति। तत् तिङन्तम् अनुपसर्गमपि अपेक्षितम् एवं खलु। अपि च अप्रतिषिद्धमपि अपेक्षितं। तद् दलकृत्ये स्फुटीभविष्यति अग्रे। नाम अनुपसर्गम् इति कुतः उक्तम् अप्रतिषिद्धम् इति कुतः उक्तं तत्सर्वम् अग्रे स्फुटीभविष्यति। उदाहरणं पश्यामः। किं द्विजः पचति आहोस्विद् गच्छति इत्यस्ति। कथयति व्याख्याता आहोस्विदिति एकः निपातः आद्युदात्तः। अत्र कश्चन विचारः अग्रे उच्यमानः वर्तते। तं विचारं पश्चात् कुर्मः। आदौ उदाहरणे अत्र स्वरव्यवस्थां पश्यामः। नाम अत्र विद्यमानं यत् तिङन्तं वर्तते अतिङन्तात् परतः यद् वर्तते तस्य तिङतिङः इत्यनेन निघातः न भवति। तस्य अत्र निषेधः क्रियते। क्रियाप्रश्नः च अत्र वर्तते। उपसर्गोऽपि कोऽपि नास्ति। उपसर्गेण योगः कश्चन नास्ति। न च प्रकृते तत्र निषेधो वा नाम प्रतिषिद्धता अपि तत्र नास्ति। कश्चन निषेधोऽपि तत्र नास्ति इति सम्यक् इत्यस्ति। अग्रे अत्र व्याख्याता किं कथयन्नस्ति तद् एकवारं पश्यामः। कथयति अत्र केचित् पूर्वं किं युक्तं तन्न निहन्यते उत्तरं तु न किं युक्तम् इति निहन्यते एव इति भावः। नाम पूर्वं यत् तिङन्तं वर्तते पचति तत् किं युक्तं वर्तते तस्य निघातः न भवति इति। परन्तु उत्तरं यत् तिङन्तं वर्तते
गच्छति तस्य निघातः भवति इति केचन कथयन्ति। अन्ये तु यद्यप्येकस्य आख्यातस्य समीपे किञ्शब्दः श्रूयते तथापि सर्वस्य संशयविषयस्य तेन योगः इति उभयत्रापि निषेधेन भाव्यमिति अन्ये केचन आचार्याः कथयन्ति। अत्र हरदत्तः काशिकाव्याख्यातुः मतमपि उपस्थाप्य कथयति। अत्र हरदत्तः ये त्वाहुः पूर्वं किं युक्तमिति ते मन्यन्ते किं मन्यन्ते अस्तु द्वयोः संशयविषयत्वं किञ्शब्देन तु श्रुतक्रियाविषयः एव प्रश्नः द्योत्यते। क्रियान्तरविषयस्तु प्रश्नः आहोस्विदित्यनेन क्रियाप्रश्न इति चोच्यते। तस्मात् तस्यैव निघातप्रतिषेधः इति हरदत्तस्य मतमपि अत्र उपस्थापितम्। प्रश्ने किं देवदत्तः पठति अत्र प्रश्नः नास्ति। एतद् दलकृत्य विचारः क्रियमाणः वर्तते। नाम अत्र किं देवदत्तः पठति क्षेपे किं शब्दः अत्र निन्दार्थः वर्तते। कथं पठति दुष्टं पठति तादृशनिन्दार्थः। क्वचित् पुस्तके किमधीयते इति प्रत्युदाहरणं दृश्यते तत्र अग्रे ज्ञास्यते। तन्नादर्तव्यं स्वोपसृष्टत्वात् नाम तत्र अधि इति उपसर्गः भवति खलु अतः तस्य आदरः न कर्तव्यः यदि तादृशं प्रत्युदाहरणं क्वचित् पुस्तके दृश्यते इति कथयति व्याख्याता। अस्तु इति अत्र विशिष्टां शङ्काम् उद्भाव्य नाम अत्र वादः अथवा पक्षान्तराणि विद्वत्सु दृश्यन्ते तदादाय अत्र उपस्थापितवान् ग्रन्थकारः व्याख्याता। अधुना वयं मूले उक्तानि प्रत्युदाहरणानि पश्यामः। क्रियाप्रश्ने इत्युक्तं खलु तत् कथयति क्रियेति किं साधनप्रश्ने मा भूत्। क्रियाप्रश्नः एव अपेक्षितः साधनप्रश्नः तु न भवेत्। किं भक्तं पचति अपूपान् वा किं भक्तं पचति अपूपान् वा। पूर्वं तु किं द्विजः पचति साक्षात् क्रियाप्रश्नः एव आसीत्। तर्हि अत्र तु किं भक्तं पचति अपूपान् वा नाम भक्तं नाम अन्नम् अन्नपाकः प्रवर्तते वा कुर्वन्नस्ति वा अथवा अपूपान् वा माल्पुवा इति हिन्द्याम् उच्यते अथवा अपूपानां पाकः प्रचलति वा इति। तर्हि अत्र साधनं नाम कारकं वर्तते एवं खलु किं भक्तम् इति कारकम् अथवा तत्र अपूपाः इति कारकरूपाः वर्तन्ते। सम्यक् साधनं नाम कारकम्। अतः प्रकृते पचति इत्येतस्य सर्वानुदात्तत्वस्य निषेधः न जातः अपि तु निघातः तिङ्गतिङः इत्यनेन प्रवृत्तः एव इति भावः। प्रश्ने किं पठति क्षेपोऽयम् अत्र निन्दा अस्ति। तत्र किं देवदत्तः पठति इति व्याख्यात्रापि उक्तं खलु अनुपसर्गे किम् अनुपसर्गं किं प्रपचति उत प्रकरोति एवं खलु। अत्र अन्यानि निमित्तानि स्युर्नाम क्रियाप्रश्नः अस्ति सर्वमस्ति परन्तु उपसर्गः अस्ति प्रपचति प्रकरोति। अतः प्रकृतेपि निघातनिशेषः न भवति परन्तु निघातः भवत्येव सर्वानुदात्तता भवत्येव। अप्रतिषिद्धं किं द्विजो न पचति अत्र प्रतिषेधः अस्ति न इति प्रतिषेधयुक्तं तिङन्तं वर्तते। अतः प्रकृतेपि निघातस्य निषेधः न भवति अपि तु सर्वानुदात्तता अर्थात् निघातः भवत्येव इति भावः। ततः अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रमधुना पठामः। तत्र व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं कुर्वन् कथयति लोपे मूले पश्यामश्चेत् तत्र सूत्रं भवति लोपे विभाषा इति। लोपे इति सप्तम्यन्तं भवति सप्तमी विभक्तेः एकवचनान्तं भवति। विभाषा इति प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तं भवति।
समीचीनं। प्रकृते व्याख्याता कथयति किं क्रिया प्रश्न इति सूत्रम् अनुवर्तते, एवं खलु। समग्रस्यापि अनुवर्तनं किं क्रिया प्रश्ने च किं क्रिया प्रश्नेन उपसर्गमप्रतिषिद्धं। तथा तिङ् तिङः इत्यतः तिङ् इति, न लुट् इत्यतः न, अनुदात्तं सर्वमपादादौ इति पदात् पदस्य एते च अधिकाराः अत्र सम्बध्यन्ते इत्यस्ति। व्याख्याता इतोपि कथयति तस्य चायमर्थः, नाम पूर्वं प्राक्तनं यत् सूत्रमत्र अनुवृत्य आयाति तस्य अयमर्थः। अर्थः अधुनैव पठितः खलु, पुनरपि स्मारयन्नस्ति, स्मारणे विशेषः अस्ति वा द्रष्टव्यं। क्रियाप्रश्ने यः किं शब्दः तस्य लोपे एवं प्रकृतसूत्रस्य अर्थः इत्थं फलति। तस्य तथा चायमर्थः इति खलु कथयन्नस्ति, तस्य चायमर्थः इति न कथयन्नस्ति। गतसूत्रस्य अर्थः तु ज्ञातः, परन्तु गतसूत्रस्य अनुवृत्या प्रकृतसूत्रस्य अर्थः कः भवति इति उच्यमानं वर्तते। यद्यपि मूले तु शेषपूर्णेन सूत्रार्थः लाघवेन उक्तः। किमो अप्रयोगे उक्तं वा, नाम किमः प्रयोगः नास्ति यदि, तर्हि उक्तः विषयः, उक्तः यः निषेधः सः विकल्पेन भवति इति भावः। सम्यक्। तथा च अयमर्थः अर्थं कथयति क्रियाप्रश्ने यः किं शब्दः तस्य लोपे तदर्थेन युक्तम् अनुपसर्गम् अप्रतिषिद्धं च तिङन्तं वानुदात्तं स्यात्। सम्यक्। सूत्रेण किमो लोपस्य अविधानात् अर्थप्रकरणादिना गम्यमानार्थत्वात् अप्रयोगः एव लोपः विवक्षितः इति। किम् इति एतस्य प्रयोगं विनापि प्रश्नाः भवन्ति खलु, अतः तस्य अप्रयोगः एव प्रकृते लोपशब्देन उच्यते। यतः किं शब्दस्य लोपव्यवस्था तत्र नास्ति इति भावः। सम्यक्। तर्हि देवदत्तः पचति आहोस्वित् पठतीति मूले अस्ति खलु, देवदत्तः पचति आहोस्वित् पठति, प्रश्नः अस्ति। यदि प्रश्नः किं देवदत्तः पचति आहोस्वित् पठति इत्यपि प्रश्नः भवितुम् अर्हति, परन्तु किम् इति न प्रयुज्यते चेत्, नाम काक्वा नाम ध्वनिविशेषेण, तत्र प्रश्नत्वं गम्यते। देवदत्तः पचति आहोस्वित् पठति इति प्रश्नः तत्र गम्यते। अतः किं शब्दस्य अत्र अप्रयोगः नाम लोपः वर्तते। अतः उक्तः यः विषयः गतसूत्रेण यदुक्तं तद् प्रकृते विकल्पेन भवति इति भावः। सम्यक्। अतः पठति इत्यस्य निघातः नापि भवति, पक्षे भवति च, तदेव अत्र पक्षे निघातः पक्षे धातुसूत्रेण आद्युदात्तता। सम्यक्। किं शब्द अप्रयोगात् अप्राप्तविभाषेयम्, अप्राप्तविभाषा एषा वर्तते। यद्वा तस्य अप्रयोगेपि अर्थेन योगात् प्राप्तविभाषा पूर्वसूत्रस्थानि प्रत्युदाहरणानि किं शब्दं त्यक्त्वा अत्र योजनीयानि। प्राप्तविभाषा एतदनन्तरं पूर्णविरामः स्थापनीयः। यद्वा तस्य अप्रयोगे अपि अर्थेन योगात्, नाम तदर्थः अत्र गम्यमानः भवति, प्राप्तविभाषा अपि एषा भवितुमर्हति इति व्याख्यातुः अभिमतं। तदनन्तरं पूर्णविरामः स्थापनीयः। ततः एतत् किं पूर्वसूत्रस्थानि प्रत्युदाहरणानि किं शब्दं त्यक्त्वा अत्र योजनीयानि। तत्र किं शब्दः नास्ति चेत् सर्वाणि प्रत्युदाहरणानि अत्रापि तानि भवन्ति इति भावः। सम्यक्। इति एतावान् विशेषः लोपे विभाषा इति सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रं प्रति वयं गच्छामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति एहि मन्ये इत्यनेन युक्तमिति। मूले आदौ सूत्रं पश्यामः। सूत्रं वर्तते एहि मन्ये प्रहासे लृट् इति। तत्र एहि इति यद्यपि क्रियापदं भवति वयं जानीमः, एणगतौ इति धातोः लोटि मध्यमपुरुषस्य एकवचने। मन्ये इत्यपि क्रियापदं भवति इत्यपि वयं जानीमः। तथापि अत्र द्वयोः अपि क्रियापदयोः अनुकरणं विहितं वर्तते। अतः अनुकृतयोः अनयोः लुप्तप्रथमान्तता अवगन्तव्या।
सम्यक् एहि मन्ये प्रहासे इति सप्तमी विभक्तेः एकवचनान्तं भवति। लृट् इति प्रथमाविभक्तेः एकवचनान्तं भवति लृट् इति च। तिङः इत्यतः तिङ् इत्यनुवर्तते, नलुट् इत्यतः न इत्यनुवर्तते। अनुदात्तं सर्वमपादादौ इति पदात् इति पदस्य इति एते च अधिकाराः अत्र सम्पद्यन्ते। तत्र एहि मन्ये इत्यनेन युक्तमिति मूले पश्यन्तु। एहि मन्ये इत्यनेन युक्तं लृडन्तं नानुदात्तं क्रीडायाम् इति व्याख्याता वदति। समुदायाभिप्रायमेकवचनम् इत्यनेन युक्तं लृडन्तम् अनेन इति एकवचनं प्रयुक्तं खलु। एहि मन्ये इत्यनेन, तर्हि एहि इति पृथक् अस्ति, मन्ये इति पृथक् अस्ति। एहि मन्ये इति आभ्याम् इति कुतः नोक्तम् इति चेत् अनयोः समुदायः अपेक्षितः। उभौ क्वचित् अपेक्ष्येते युगपत् एककालावच्छेदेन वाक्ये, अतः एकवचनं प्रयुक्तम्। इत्यनेन युक्तं लृडन्तं, लृट् इति पदेन अयमर्थः आयातः, लृडन्तं नानुदात्तं क्रीडायां। क्रीडार्थः प्रहासशब्दात् तत्र लभ्यते। कथयति अन्यथा आख्याते द्वे आङ् चापरः इति बहुवचनप्रसङ्गः इति, एवं खलु। नाम एहि इति एकम् आख्यातम्, एकं तिङन्तपदं, मन्ये इति अपरं तिङन्तपदम्, आङ् अपरः। एहि इत्यत्र आङ् इति त्रयः, नाम बहवः अत्र स्युः, बहुवचनं तर्हि प्रयोक्तव्यं स्यात्। मया तु आभ्याम् इत्येव उक्तं खलु, व्याख्यातः तु कथयति बहुवचनं स्यात्। नाम एहि मन्ये इत्येभिः युक्तम् इति वा वक्तव्यं तर्हि भवेत्, एवं खलु। तर्हि एहि मन्ये इत्यनेन युक्तं यल्लृडन्तं तन्नानुदात्तं, नाम अनुदात्तं न भवति क्रीडायां प्रहासे गम्यमाने इति। तर्हि तत्र उदाह्रियते। मन्यसे भोक्ष्यसे इत्यर्थः। एहि मन्ये भक्तं भोक्ष्यसे इति मूले पश्यन्तु। एहि मन्ये भक्तं भोक्ष्यसे, भुक्तः तत्त्वतिथिभिः, भुक्तं तत् इति भवेत् खलु। भुक्तः इति कथं, सत्यं सत्यं सत्यम्, अनुस्वारः लुप्तः अस्ति मम पुस्तके, सः योजनीयः। एहि मन्ये भक्तं भोक्ष्यसे, भुक्तं तत्तु अतिथिभिः। अधुना आगतः अन्नं खादनीयमिति कृत्वा, परन्तु अन्नं नास्ति अधुना, अतिथिभिः भुक्तः, खलु। कथयति प्रहासे च मन्योपपदे मन्यतेरुत्तम एकवच्च इत्यादिना मन्ये भोक्ष्यसि पुरुषव्यत्ययः स च अस्माभिः पूर्वं सुष्ठु पठितः वर्तते। इदञ्च वृत्तिकारमतरीत्या प्रत्युदाहरणविषये चिन्तितवान् वा? प्रहासे किम्? अस्तु, तत्पश्चात् पश्यामः। तर्हि उदाहरणं पश्यामः आदौ। उदाहरणं दृष्टमेव यद्यपि। एहि मन्ये भक्तं भोक्ष्यसे, एवं खलु। तर्हि प्रकृते भुक्तः भुक्तं तत्त्वतिथिभिः, तर्हि प्रकृते तदेव, नाम प्रहासः गम्यमानः वर्तते। एहि मन्ये इति आभ्यां योगः अपि वर्तते, अपि च अतिङन्तात् परतः भोक्ष्यसे इति तिङन्तमपि वर्तते। अतः अस्य तिङतिङः इत्यनेन यः निघातः प्राप्तः सः न भवति इति भावः। अतः प्रकृते तदेव सतिशिष्टस्वरः स्वरद्वारा स्य इत्यत्र विद्यमानः अकारः उदात्तः भवति, अन्येषां सर्वमानुदात्तता भवति। ततः उदात्तानुदात्तस्य स्वरितः इत्यनेन स्वरितविधानमपि भवति। प्रत्युदाहरणं प्रहासे किम्? एहि मन्यसे ओदनं भोक्ष्ये इति सुष्ठु मन्यसे गत्यर्थलोटा लृट् इत्यनेनैव सिद्धे नियमार्थोऽयमारम्भः। एहि मन्ये युक्ते एहि मन्ये युक्ते प्रहास एव नान्यत्र। एहि मन्यसे ओदनं भोक्ष्ये इति सन्ति अत्र अन्येपि विचाराः। व्याख्यायाञ्च एहि मन्ये भक्तं भोक्ष्यसे इति नाम प्रहासो, तत्र पङ्क्तिः पठिता खलु अस्माभिः। मन्यसे भोक्ष्ये इत्यर्थे प्रहासे च मन्योपपदे इत्यादिना मन्ये भोक्ष्यसे इति पुरुषव्यत्ययः इति एतावत्पर्यन्तम् अस्माभिः व्याख्याभागः अपि पठितः वर्तते। इदञ्च वृत्तिकारमतरीत्या इति यदग्रे उच्यमानं वर्तते, तद् वयम् अग्रिमे पाठे पठिष्यामः। ततः आरभ्य
अपि च प्रत्युदाहरणविचारः यः सूत्रे वर्तते तं प्रत्युदाहरणविचारमपि अग्रे करिष्यामः। अन्यान् अपि विशेषान् सर्वविधान् पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिमं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च तिङन्तस्वरप्रकरणस्यास्य अस्माकं क्रमे एषः तृतीयः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।